इदानीमहम् इस्तान्बुल् इति स्थाने अस्मि, टर्की राज्ये। अत्र अहं भारततः अमेरिकां प्रति गमनसमये टर्किश् एर्लैन्स् इति विमानयान कम्पनी अस्ति, तस्मिन् अहम् आगतवान्। प्रातःकाले अद्य 7:00 मुम्बै विमानतलतः विमानयानम् आसीत्। 7 होरा दूरमेव, 7 होरा यात्रा दूरमस्ति। अत्र आगतवान् इदानीम्। अद्य 2020 वर्षस्य जनवरी मासस्य 10 दिनाङ्कः। अतः अत्र आगत्य इदानीं प्रतीक्षां कुर्वन् अस्मि। इदानीम् अत्र समयः अस्ति मध्याह्नसमये। अहं पश्यामि, मध्याह्नसमये अत्र समयः अस्ति 1:00। मम यानमस्ति डल्लास् प्रति, मम विमानयानमस्ति 1425 डल्लास् TK0191, इत्युक्ते 25,200 मम यानम् TK191 डल्लास् मम गमनस्थानमस्ति। इदानीम् अहम् अत्र प्रतीक्षां कुर्वन् अस्मि। टर्की इस्तान्बुल् इति स्थानम् अहं पूर्वमेव उक्तवान्। टर्की इति राष्ट्रे अस्ति, किन्तु मम हस्ते वीसा नास्ति। एतस्य प्रवेशन पारपत्रं तु अस्ति एव, पास्पोर्ट् अस्ति, किन्तु एतस्य राज्यस्य कृते मम हस्ते वीसा नास्ति, तद् भिन्नपत्रम् आवश्यकम्। अतः अहम् अत्र एव इंटर्नेशनल ट्रान्स्फर्स् इति स्थानं प्रति गच्छन् अस्मि। मेडिटरेनियन् समुद्रस्य तीरे अस्ति टर्की इति स्थानं। बहु सुन्दरस्थानं। बालिवुड् बहूनि चलनचित्राणि, तेषां चित्रीकरणम् अत्र टर्की मध्ये एव कृतवन्तः। अधिकाधिक मुस्लिं जनाः एव अत्र इदानीं निवसन्तः सन्ति। भारतात् अपि बहवः जनाः अत्र आगत्य कार्यं, व्यवसायम्, आपणं सर्वं कुर्वन्तः सन्ति एव। भारतजनाः तु सर्वत्र सन्ति। इदानीम् अहम् अत्र इंटर्नेशनल ट्रान्स्फर्स् इति स्थानं प्रति गच्छन् अस्मि। तत्र एव मम विमानयानस्य गेट् A3 इति स्थानं प्रति अहम् इदानीं गच्छन् अस्मि। तत्र गत्वा अहं तदनन्तरं ततः दृश्यानि अहं दर्शयामि। धन्यवादः। इंटर्नेशनल ट्रान्स्फर्स् मध्ये तु बृहत् पङ्क्तिः अस्ति, अहं चिन्तितवान् किं करणीयं, तदनन्तरं दृष्टवान् अत्र टर्किश् एर्लैन्स् तेषां फास्ट् ट्राक् इति व्यवस्था अस्ति। अत्र इदानीं गच्छामि। फास्ट् ट्राक् मध्ये झटति एव सर्वं तेषाम् आरक्षणपरिशोधनां सर्वं ते कृत्वा मां प्रेषयति। अतः इदानीम् अहं फास्ट् ट्राक् स्थानं प्रति गच्छन् अस्मि। इदेतदेव फास्ट् ट्राक् स्थानस्य किं वदामि, प्रवेशनद्वारं। किन्तु अत्र आरक्षकपरिशोधनम् अभवत्। अत्र इदानीम् अहम् उक्तवान् एव, अस्यां पङ्क्तिमध्ये सम्मर्दः बहु न्यूनम् आसीत्। अतः इतः अहं फास्ट् ट्राक् रूपेण स्वीकृत्य इदानीम् इंटर्नेशनल डिपार्चर्स् इति स्थानं प्रति गच्छन् अस्मि। बृहत् विमानयानस्थानमेव, बहु बृहत् एव। इत्युक्ते अहं किं वदामि, एकवारं विमानयानस्य पतनं, लैंडिंग तदनन्तरं 15 निमिषस्य अनन्तरमेव तद् स्थगनं कृत्वा तदनन्तरं वेस्टिब्यूल् एरो ब्रिड्ज् सर्वं
कनेक्षन् अभवत् इत्युक्ते 15 निमिषं तत्र केवलम् एर्पोर्ट् मध्ये अटनमेव 15-20 निमिषमेव एतादृशं बृहत् एर्पोर्ट् अस्ति जनाः अपि न्यूनमेव अहं किं वदामि भारतदेशस्य अपेक्षया विमानयानस्थाने बहु न्यूनाः एव जनाः अपि इदानीम् अहम् अत्र एव गेट् A3 इति स्थानं प्रति सम्यक् रीत्या एव सज्जीकरणमस्ति सम्यक् रीत्या एव अत्र सर्वम् इण्डिकेशन् सर्वं सम्यक् एव बृहत् एर्पोर्ट् इति अहं पूर्वमेव उक्तवान् अत्रैव डिपार्चर् गेट्स् स्थानमस्ति अत्र गेट्स् ABCD सर्वं लिखितमस्ति इदानीं पश्यामि गेट् A3 कुत्र इति तत्र पश्यतु प्रदर्शनफलके 225 इति यदि वयं पश्यामः चेत् तत्र डल्लास् TK0191 इति लिखितमस्ति बहवः आपणाः सन्ति तत्र इस्तान्बुल् एर्पोर्ट् मध्ये जनाः अपि इदानीं तु अत्र बहवः जनान् अहं दृष्टवान् इस्तान्बुल् एर्पोर्ट् स्थाने प्रति अहम् आगतवान् इदानीं बहूनि आपणानि सन्ति एव सम्यक् रीत्या सर्वम् अत्र सज्जीकरणं ते कृतवन्तः all the big brands Gucci and all those big brands are here electronic shops and everything it's very nicely done duty free आपणानि अपि अत्र सन्ति एव इदानीं गेट् A3 इति कुत्र इति अन्वेषणं कुर्वन् अस्मि इदानीमहम् अत्र टर्किश् एर्लैन्स् तेषां लाञ्ज् अस्ति तत्र आगतवान् अत्र किञ्चित् भोजनं कृत्वा किमपि अपि पीत्वा अहं गच्छामि समयः अधिकः नास्ति मम हस्ते किन्तु अत्र तु बहूनि खाद्यपदार्थानि सन्ति एव बहु सम्यक् रीत्या ते सर्वम् अत्र सज्जीकरणं कृतवन्तः यस्य मधुपान इच्छा अस्ति तस्य कृते मधुपानव्यवस्था अपि अस्ति अहम् इदानीं किञ्चित् किमपि झटति एव खादनं कृत्वा गच्छामि बहु सम्यक् रीत्या एव लाञ्ज् मध्ये व्यवस्था अस्ति अहं सर्वं झटति एव इदानीं दर्शयन् अस्मि मम हस्ते समयः नास्ति केवलं 10 निमिषमेव अत्र अहं स्थास्यामि तदनन्तरं मम द्वारं प्रति विमानयानस्य द्वारं प्रति अहं गच्छामि किन्तु बहु सम्यक् रीत्या अत्र लाञ्च् मध्ये ते सर्वं सज्जीकरणं कृतवन्तः अहं पश्यामि कस्य स्थानं लप्स्यते उपवेष्टुं सर्वत्र सम्मर्दः एव अत्र बहवः यात्रिकाः अत्र आगत्य इदानीम् उपविशन्तः सन्ति इदानीम् अहं मम कृते इदानीं मया स्थानं लब्धम् अत्र अहम् उपविशामि पश्यामि किम् अत्र लप्स्यते मम कृते तद् खादनं कृत्वा पीत्वा अहं झटति एव इदानीं गच्छामि मम तु गेट् A3 एव A3 मध्ये A3 इत्युक्ते न्यूनातिन्यूनं 22 निमिषस्य पादयात्रा इत्युक्ते इतः वाकिङ्ग् डिस्टेन्स् अस्ति अतः इतः अहं झटति एव गच्छामि अहं विमानयानस्य प्रस्थानद्वारं प्रति गच्छन् अस्मि अत्र इतः द्रष्टुं शक्नोमि एव टर्किश् एर्लैन्स् तेषां विमानयानानि दूरे अस्ति इण्डिगो इति विमानयानं तत्र पश्यतु एतदेव इण्डिगो तदनन्तरं तत्र थाई एर्वेस् विमानयानम् अस्ति इण्डिगो मध्ये एव अहम् आगतवान् किमर्थमिति वदामि चेत् भारतात् मुम्बैतः प्रातःकाले टर्किश् एर्लैन्स् विमानयानद्वयमस्ति
एकं तु टर्किश् एर्लैन्स् तेषामेव स्वस्य विमानयानं, द्वितीयमस्ति जनाः भारततः बहवः आगच्छन्ति इदानीम्, अतः ते किं कृतवन्तः, इण्डिगो तैः सह तेषां कोड् शेर् एग्रीमेण्ट् अस्ति। इत्युक्ते ते इण्डिगो विमानयानेन जनाः आगच्छन्ति, इण्डिगो जनाः इण्डिगो 6E फ्लैट् टिकेट् उपयुज्य, किन्तु कोड् शेर् फ्लैट् इत्युक्ते TK टर्किश् एर्लैन्स् फ्लैट् संख्या मध्ये अपि बुकिङ्ग् कृत्वा ते इण्डिगो मध्ये जनानां कृते व्यवस्थां कृतवन्तः सन्ति। इदानीं गेट् A इति प्रस्थानद्वारं प्रति गच्छन् अस्मि। मम तु गेट् A3 मध्ये एव, इतः दूरमधिकमेव। तत्र लिखितमेव, लाञ्ज् मध्ये लिखितमेव प्रायशः 25 निमेषस्य दूरम् अस्ति इति, किन्तु तद् सत्यमेव। इदानीमहं पादाभ्यां गच्छन् अस्मि एव विमानयानस्य द्वारं प्रति गेट् A3 मध्ये। एतद् गेट् C4 अस्ति। एतादृशम् A3 यत्र लिखितमस्ति तत्र एव मम विमानयानप्रस्थानम्। बृहद् एर्पोर्ट् इति अहं पूर्वमेव उक्तवन्तः। भारते अपि इदानीं नूतन विमानयानस्थानानि एतादृशमेव ते निर्माणं कुर्वन्तः सन्ति। इत्युक्ते नवी मुम्बै मध्ये एतादृशं बृहत् विमानयानस्थानकमेव ते गतवर्षे उद्घाटनं कृतवन्तः, यत्र मोदी महोदयः आगत्य उद्घाटननिर्वहणं कृतवान्। तत्र अहं गतवान् एव, मम कृते विशेष तत्र आमन्त्रणम् आसीत्, अतः तद् गत्वा दृष्टवान्। किन्तु एर्पोर्ट् मध्ये अहं न गतवान्, इत्युक्ते नवी मुम्बै एर्पोर्ट् मध्ये अहम् इदानीं न गतवान्। अत्र इदानीं पश्यतु, एर्पोर्ट् मध्ये रेनोवेशन् कार्यं प्रचलन् अस्ति, अतः गेट् A3 प्रति मार्गमध्ये तु सर्वम् एतादृशं स्कफोल्डिङ्ग् सर्वं सन्ति, तेषाम् इदानीं रेनोवेशन् कार्यं प्रचलन् अस्ति। किन्तु बहु सम्यक् रीत्या विमानयानस्य व्यवस्था सर्वं, महान् आनन्दः जातः एतत् सर्वं दृष्ट्वा। सिस्टमेटिक् रीत्या एव अत्र बास्, मैकेल् कोर्स् एतादृशं तेषां ब्राण्डेड् शाप्स् अस्ति। गेट् AB अधः एव इदानीम् अधः गच्छन् अस्मि। इतः डल्लास् प्रति 13 होरायाः विमानयानयात्रा एव, 13 होरायाः यात्रा अस्ति। इतः तत्र दूरदर्शनं भवति इति अहं चिन्तयामि। विमानयाने वैफै भवति, अतः मम हस्ते पुस्तकानि अपि सन्ति, अतः प्रश्नः न भवति। किञ्चित् अहं शयनमपि करिष्यामि विमानयाने, अतः प्रश्नः न भवति। 13 होरायाः यात्रा सुखेन एव अहं करिष्यामि इति चिन्तयामि। A1, A2 to 11, इदानीम् A3 इति स्थानं प्रति गच्छन् अस्मि। A2 तु अत्र एव अस्ति, अतः अग्रिमप्रवेशनद्वारम् A3 इति अहं मन्ये। तदेव, तत्र इदानीं प्रवेशन अनुमति अपि दत्तवन्तः, इत्युक्ते बोर्डिङ्ग् गेट्स् उद्घाटितमस्ति प्रस्थानस्य कृते इति अहं पूर्वं दर्शनफलके पठितवान्, अतः अत्र गत्वा पश्यामि।
A2B इदानीम् A2 अभवत्। इदानीं तु इतः A3 अत्रैव दक्षिणभागे अस्ति। A3 इति द्वारं डाल्लस् तत्र लिखितमेव। तत्र इदानीम् अहं गच्छामि। डाल्लस् पश्यतु। डल्लास् मध्ये इदानीं समयः केवलं 55:04 प्रातःकाले। अतः होरात्रयस्य दूरमस्ति इतः डल्लस् इति स्थानं प्रति। तत्र मम पितुः भगिन्याः पुत्रः श्यामः आगच्छति। सः तत्र निवसति। तस्य पत्नी सङ्गीतया, तदनन्तरं पुत्रः पोन्नुण्णी, तदनन्तरं तत्र तस्य पुत्री अपि अस्ति गौरी। सा तु तस्य कार्यार्थम् अन्यस्थाने इदानीम् अमेरिका मध्ये एव निवसति, गृहे डल्लास् मध्ये न निवसति। तत्र श्यामः आगच्छति। अतः प्रथममहं श्यामस्य गृहं गच्छामि। अद्य रात्रौ तत्र निवासं कृत्वा श्वः ततः फ्लोरिडा मियामी इति स्थानं प्रति रात्रौ एव मम प्रस्थानं भवति।